नामयज्ञो यत्रेतेन यज्ञेन यजन्ते सर्वमेव प्रतिष्ठितं भवति। हरिः ओम। मंगलमूर्ति गणेशंबिका शर्विद प्रतिष्ठा सुप्रतिष्ठा वर्धो भवः। हरि ओम विष्णु विष्णु। श्री सुचिदा मुकुंद सचिदानंद राज्य वर्तमाने श्री श्वेतवराह कल्पे गणपति वं हवामहे प्रियाणं पा प्रियपति वं हवामहे निधीनं पा निधिपति वं हवामहे वसो मम अहम जानि गर्भदुम मा त्वम जांसि गर्भदुम नमो गणेभ्यो गणपति विषभो रूपेभ्यो विश्वरूपे विषभो नमो नमः। ओम सुमुखी चेकदंतो कपिलो गजकर्ण लंबोदर शविक्त विनाश विनायक धूम्रकेतु गणाध्यक्षो बालचंद्र गंधोदस्स नमनि भित्यरं विवाहेश प्रवेशे निर्गमे संग्रामे संकटे च विघ्नतस्य मंगलमूर्ते गणेशंबिकाय नमो नमः। पाद्यं अर्घ्यं आत्मगन्धं समर्पितार्वक्षणं उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कज मंगलमूर्ति गणेशंबिकाय नमः। ओम काराय नमः। ओम लक्ष्मीदेव्यै नमः। ओम ब्रह्मणे नमः। ओम विष्णवे नमः। ओम शिवशंकराय नमः। ओम कुलजादेव्यै नमः। ओम चतुष्षष्टिगुण्ये नमः। ओम सूर्याय नमः। ओम चंद्रमसे नमः। ओम भौमाय नमः। ओम बुधाय नमः। ओम बृहस्पते नमः। ओम शुक्राय नमः। ओम शनिश्चराय नमः। ओम राहवे नमः। ओम केतवे नमः। ओम पंचलोकपालेभ्ये नमः। दशदिक्पालेभ्ये नमः। सप्तगिरितमातृकेभ्ये नमः। सप्तवसुधाराय नमः। अधिदेवताय नमः। प्रतिदेवताय नमः।